स्वामिना चरणयोः नमस्कारं तथा च उपस्थिताः सर्वे संस्कृतछात्राः सर्वे संस्कृतेन नाम संस्कृतमाध्यमं स्वीकृत्य ते सर्वे अत्र पठन्तः तथा अत्र उपस्थिताः सर्वे विद्वांसाः सर्वान् मम नमस्कारः किञ्चित् अहं परिचयं ददामि आदौ अहं मम नाम शिवरामः कुलकर्णी अहं BSNL इति स्थापनायाम् अहम् अभियन्तारूपेण अधुना कार्यरतो अस्मि तत् अष्टनववर्षेभ्यः पूर्वं मम किञ्चित् सम्पर्कः आगतः अस्माकं यत् प्रशिक्षणमस्ति द्वादशदिनात्मकं प्रशिक्षणं तत् प्रशिक्षणं मया कृतमस्ति पण्डर्पुरे अनन्तरं किञ्चित् संस्कृतभारतीकार्ये अहं किञ्चित् संलग्नः अभवम् अनन्तरं संस्कृतसम्भाषणशिबिरं 30 अधिकसम्भाषणशिबिराणि मया चालितानि तत्र सन्ति अधुना किञ्चित् स्थानान्तरणं जातमस्ति अधुना अहं हुब्बळ्ळि इति नगरे तत्र मम निवासः मम मूलकार्यक्षेत्रं तु पश्चिममहाराष्ट्रपुणेप्रान्ततः कोल्हापुरजनपदं किन्तु अधुना यथा स्थानान्तरं जातमस्ति अस्माकं सर्वे वयं जानीमः संस्कृतभारतीकार्यं वर्धमानम् अस्ति सर्वत्र तथा तत्र गत्वापि तत्रस्थ एकं दायित्वं तत्र मया दत्तमस्ति गीताशिक्षणप्रमुखरूपेण नाम तत्र महाराष्ट्रे अहं गीताशिक्षणस्य एव तत्र कार्यम् अहं स्वयं कुर्वन् आसं तदेव कार्यं तत्र अस्माकं तत्र दत्तमस्ति बहु आनन्ददायकविषयः अत्र संस्कृतेन सर्वे अत्र वदन्तः तत्र सन्ति अहमपि 8 वर्षेभ्यः पूर्वं किमपि न जानामि स्म किन्तु अस्माकं संस्कृतभारती एका विशिष्टा पाठनपद्धतिः अस्ति ते किमपि न जानन्ति कदापि ते संस्कृतेन न उक्तवन्तः मम सदृशाः ते अपि बहु उत्तमरीत्या ते संस्कृतेन ते वक्तुं ते शक्नुवन्ति केवलम् अस्माकं वयं अहं चिन्तयामि सर्वेषाम् अवगमनमस्ति अस्माकं 10 दिनात्मकं यत् सम्भाषणशिबिरं भवति तदा 10 दिनात्मकशिबिरानन्तरं किमपि न जानाति चेदपि सः बहु उत्तमरीत्या किं भवति तत्र सर्वं व्याकरणस्य अध्ययनं भवति इति न किन्तु अहं संस्कृतेन वक्तुं शक्नोमि संस्कृतभाषा व्यवहारीभाषा अस्ति अनया भाषया व्यवहारः भवितुम् अर्हति इति पद्धत्या एकं तत्र किं भवति धैर्यं तत्र आगच्छति संस्कृतसम्भाषणानन्तरं भवे अस्माकं संस्कृतभारतीमध्ये तादृशपद्धत्याः किञ्चित् अस्माकं स्वस्य स्तरवर्धनाय भिन्नभिन्नमार्गाः वर्गाः तत्र भवन्ति प्रशिक्षणवर्गः अस्माकम् अस्ति बहु गभीरवर्गः सः भवति अनन्तरं ये शिक्षकाः नाम किञ्चित् प्रशिक्षणशिबिरे ये पाठितुम् इच्छन्ति वा तादृशसामर्थ्यम् अस्ति तेषां कृते प्रगतप्रशिक्षणमपि तत्र भवति गतवर्षे एव अस्माकम् अक्षरे बेङ्गळूरुमध्ये 10 दिनात्मकं प्रशिक्षणमपि मया तत्र कृतं तत्र अस्ति सहजतया वयं सर्वे बहु आनन्ददायकविषयः अत्र सर्वे परस्पर सम्भाषणमपि सर्वे संस्कृतेन ते कुर्वन्तः सन्ति संस्कृतं बहु सरला भाषा अस्ति बहु सुगमा भाषा अस्ति संस्कृतभारती पश्यतु अस्माकं लक्ष्यं किं तर्हि 800 वर्षात् पूर्वम् अस्माकं देशे ऐश्वर्यम् आसीत् अस्माकं देशे वैभवं तत्र आसीत् तत् वैभवं पुनः आनेतव्यम् एतत् अस्माकं लक्ष्यमस्ति अत्र गुरुकुलस्य अपि भवेत् वा संस्कृतभारतीसङ्घटनस्य भवेत् अस्माकं लक्ष्यं तत् लक्ष्यमस्ति तत् लक्ष्यं साधयितुं संस्कृतम् इति एकः विषयः वयम् अत्र स्वीकृतः जनानां मध्ये संस्कृतविषये प्रीतिः अस्ति सर्वे जानन्ति संस्कृतभाषा सुन्दर्यभाषा अस्ति सुगमा भाषा अस्ति वयं संस्कृतस्य विषये जनानां मध्ये प्रीतिः अस्ति किन्तु किञ्चित् भावः एषा भाषा बहु कठिना भाषा अस्ति अहं वक्तुं न शक्नोमि एषः एकः भावः अस्ति इतोपि एकः भावः संस्कृताध्ययनस्य उपयोगः कः संस्कृताध्ययनेन किं तत्र भवति तर्हि मानसद्वयं तत्र भवति एकं मानसं संस्कृतं बहु कठिनमस्ति द्वितीयं मानसमस्ति संस्कृत अध्ययनस्य उपयोगः कः एका उक्तिः अस्ति या विद्या सा विमुक्तये किन्तु अधुना कथं जातमस्ति अस्माकं शिक्षणस्य या व्यवस्था अस्ति या विद्या सा नियुक्तये इति पद्धत्याः शिक्षणस्य अस्माकं व्यवस्था अधुना जाताः यत्र संस्कृतभारतीमध्ये अस्माकं मानसद्वयं परिवर्तनीयम् एकं संस्कृतं सरलमस्ति संस्कृतं सुलभमस्ति संस्कृतेन सम्भाषणं भवितुम् अर्हति द्वितीयं मानसं संस्कृतस्य नैके नैके उपयोगाः तत्र सन्ति केवलवेदान्तस्य तु अध्ययनम् अस्माकं तु अन्तिमं लक्ष्यम् अस्ति तत्र किन्तु सर्वे वेदान्तस्य एव अध्ययनं कुर्वन्ति इति अपि न यदि कोऽपि आयुर्वेदे यदि पठितुम् इच्छन्ति मम शिबिरे एका भगिनी बेङ्गलूरुतः सा आगतवती
सा आङ्ग्लभाषायां नृत्यविषये भरतमुनिः तत्र सा आङ्ग्लभाषायां भाषान्तरितः सा सर्वं तत्र पठितवती. किन्तु कथमस्ति भाषान्तरे तत्र बहवः दोषाः तत्र सन्ति, बहवः दोषाः तत्र सन्ति. किन्तु अस्माकं सामर्थ्यं नास्ति संस्कृतस्य, तर्हि सर्वे किं कुर्वन्ति आङ्ग्लमाध्यमेन सर्वे ते सर्वे पठन्ति. किन्तु भाषान्तरं यदा भवति तदा यः भाषान्तरं करोति सः किं करोति, स्वस्य विचारान् अपि तत्र योजयति. तत् योजयित्वा मूलविचाराः किञ्चित् किं भवति, कलुषिताः तत्र भवितुं तत्र अर्हन्ति. तर्हि एका भगिनी तत्र केवलश्लोकं पठितुं, नाम सः यत् पठितवती आङ्ग्लभाषायां, सा उक्ते अनया पद्धत्या नृत्यं भरतनाट्यस्य भवितुं न अर्हति. किन्तु तस्य समीपे सामर्थ्यं नासीत्. कस्य सामर्थ्यं नासीत्? मूलसंस्कृतपठनस्य सामर्थ्यं नासीत्. तर्हि तद् मूलं पठनीयम् इति पठितुं सः अस्माकं शिबिरे तत्र आगतवती. तर्हि अस्माकं देशे गतचत्वारिंशत् वर्षतः संस्कृतभारती तत्र कार्यम् एतादृशपद्धत्यः कुर्वन्ति तत्र अस्ति. एकाशीतितमे वर्षे अस्माकं कर्णाटकप्रान्ते, कर्णाटकप्रान्तम् अस्माकं संस्कृतभाषायाः कृते वा संस्कृतभारतीसङ्घटनस्य कृते बहु अनुकूलप्रदेशः. नाम अस्माकम् एकाशीतितमे बेङ्गळूरु अस्माकं प्रथमं सम्भाषणशिबिरं तत्र जातं. मम भवतः नाम किं? मम नाम जनार्दनः. भवतः नाम किं? मम नाम कृष्णशास्त्री. इति पद्धत्याः एकस्य विशिष्टस्य पाठन एकस्याः पद्धत्याः विकासः तत्र आरम्भः तत्र जातः. बहवः तत्र अस्माकं कार्यक्रमाः अपि तत्र सन्ति. संस्कृतकुटुम्बमपि अस्माकम् एकं साहित्यनिर्माणं, पुस्तकानां निर्माणं, पाणिनिशास्त्र अध्ययनपर्यन्तं. तर्हि अधुना एकः अस्माकं प्रायशः अस्माकं कार्यस्य तत्र षड् आयामः तत्र सन्ति. बालकेन्द्रम् इति अस्माकम् एकः आयामः. द्वितीयः आयामः तु अस्माकं सम्भाषणशिबिरम्. एतत् अस्माकं किम् अस्ति? आत्मा अस्ति. संस्कृतभारतीसङ्घटनस्य सम्भाषणशिबिरम् एतत् अस्माकं मूल अस्माकं कार्यमस्ति. अनन्तरं गीताशिक्षणकेन्द्रं. गीताशिक्षणकेन्द्रं नाम गीतया माध्यमेन संस्कृतं, संस्कृतमाध्यमेन तत्र गीता तत्र पठनानां मध्ये गीताविषये किञ्चित् रुचिः सर्वेषां मनसि तत्र अस्ति. तर्हि आदौ वयं सार्धवर्षपर्यन्तं किञ्चित् गीतायाः कृते यत् आवश्यकं व्याकरणमस्ति तत् पाणिनीपद्धत्याः वयं तत्र पाठयामः. अस्माकं या पद्धतिः अस्ति पाठनपद्धतिः, सा पद्धतिः पाणिनीपद्धत्याः. किञ्चित् सूत्राणाम् उपयोगं कृत्वा, अधिककठिनता भासते चेत् सूत्राणाम् उल्लेखं न कृत्वा किन्तु सूत्राणाम् अर्थं स्वीकृत्य तथा एव वयं पाठनं सर्वे वयं कुर्वन्तः. अस्मात् किञ्चित् सार्धवर्षपर्यन्तं व्याकरणस्य आरम्भिक तत्र किं भवति, पाठनं भवति, अध्ययनं भवति. अनन्तरं छात्राणां स्तरानुसारेण पुनः सार्धवर्षपर्यन्तं सम्पूर्णगीतायाः प्रथम अध्यायतः अष्टादश अध्यायपर्यन्तं तत्र वयम् आकाङ्क्षापद्धत्याः किञ्चित् वयं सर्वा गीता तत्र पाठयामः. किञ्चित् षड् षड् अध्यायानां तत्र विभागाः अपि तत्र कृताः. षट् अध्यायानाम् अध्ययनं करणीयम्. एका लघुपरीक्षा तत्र भवति. अनन्तरं द्वादश अध्यायपर्यन्तं किञ्चित् अध्ययनं तत्र करणीयं. पुनः एका लघुपरीक्षा, अन्तिमा एका परीक्षा. अनया पद्धत्या अधुना ये एतादृशपद्धत्याः ये पठितवन्तः ते अग्रे गत्वा किं कुर्वन्ति, ते वर्गं ते स्वीकुर्वन्ति, शिक्षकरूपेण ते कार्यं कुर्वन्ति. अनया पद्धत्या किञ्चित् गीताशिक्षणकेन्द्रस्य किञ्चित् कार्यम् अस्माकं सामर्थ्यानुसारेण वयं सर्वे तत्र कुर्वन्तः स्मः. बहु आनन्ददायकविषयः. अत्र परस्परसंवादः अपि संस्कृतेन भवति, विषयः बहु उत्तमः. अनन्तरं ग्रामे अपि अस्माकं तत्र लक्ष्यमस्ति. अत्र संस्कृतभाषा अस्माकं देशे व्यवहारभाषा आसीत्. अस्माकं देशस्य एषा भाषा तत्र आसीत्. आङ्ग्लभाषायां वयं वदामः किन्तु तेषां सः भाषा अस्ति, तेषां सः मातृभाषा अस्ति. इत्युक्ते किमपि विशेषं ते न अनुभवन्ति. वयम् आङ्ग्लभाषा जानीमानां तेषां कृते किमपि विशेषं नास्ति. यदि वयम् अस्माकं भाषा यदि वयं जानीमः चेत् तदा एव ते किञ्चित् अस्माकं तत्र किञ्चित् गौरवः, कीर्तिः तदा एव भवति यदा वयम् अस्माकं भाषा यदा वयं जानीमः. तत्र पश्यतु कन्नडभाषायाः उत्तमः अभ्यासः करणीयः अस्ति चेत् तत्र संस्कृतस्य आवश्यकता तत्र वर्तते. यदा वयं वदामः तं हिसर् एनु, किञ्चित् वयं वदामः एषः किमस्ति शुद्धकन्नड इति वदति. तम् इति नाम किं? तद् इति सर्वनामस्य तम् इति द्वितीय एकवचनं रूपम् अस्ति. तम् इति मूलकन्नडशब्दः एव नास्ति, संस्कृतशब्दाः एव. अत्र नीर् इति शब्दस्य उपयोगः भवति. नीरशब्दः तु संस्कृतशब्दः एव, सः कन्नडभाषिकशब्दः तत्र नास्ति एव. हत्र मनियद हत्र अत्र एतस्य किञ्चित् अपभ्रंशः, अन्य किमपि नास्ति. अत्र यदा समीपस्थः अस्ति तदा वयं किं वदामः? अत्र इति वदामः. तत्र कन्नडभाषायां केवलं हत्र हकारः एकः अधिकः तत्र योजितः. नाम कन्नडभाषायाः मूलभाषा संस्कृतभाषा अस्ति, एषा सिद्धता अत्र अस्ति. तर्हि किञ्चित् बहु आनन्ददायकविषयः अत्र संस्कृतभारतीपक्षतः
किमपि साहाय्यम् अपेक्षितं सम्भाषणशिबिराणां विषये वा किञ्चित् अधिकव्याकरणविषयकम् अस्माकं समीपे विद्वांसजनाः सन्ति तादृशसामर्थ्यशाली संस्कृतं मम अधिकम् अत्र अभ्यासः नास्ति कथं तत्र अस्ति केचन जनाः कार्यं कुर्वन्तः जनाः अपि सन्ति नाम अत्र यथा अहं बि एस् एन् मध्ये कार्यं करोमि किञ्चित् समयम् अत्र दत्वा तत्र गीताप्रसारस्य वा तादृशपद्धत्या सम्भाषणक्षेत्रस्य यथा यथा गतवर्षे हुब्बळीनगरे तत्र अष्टोत्तरशतशिबिराणाम् आयोजनं तत्र धारवाड् हुब्बळीनगरं मिलित्वा तत्र मासत्रयेषु तत्र 108 शिबिराणि तत्र किञ्चित् विंशतिः पञ्चविंशतिः शिक्षकाः केचन शिक्षकाः शृङ्गेरीतः अपि तत्र आगताः वयं तादृशशिबिराणि तत्र स्वीकृतवन्तः नाम जनानां मध्ये रुचिः अस्ति केवलं कार्यं कर्तुं तादृशसामर्थ्यशीलशिक्षकाणाम् एव निर्माणं महोदयाः तथा सर्वे उत्तमरीत्या तत्र कार्यं कुर्वन्तः सन्ति संस्कृतभारतीसङ्घटनस्य उद्देशः अस्ति जनाः संस्कृतेन किञ्चित् ते वदेयुः अस्माकं लक्ष्यं किं केवलं संस्कृतेन सम्भाषणं करणीयम् एतदेव अस्माकं लक्ष्यं नासीत् अस्माकं प्रथमं सोपानं वयं परस्परं किञ्चित् संस्कृतेन वदामः अग्रिमे सोपाने गत्वा किञ्चित् वयं किं कुर्मः संस्कृतव्याकरणस्य किञ्चित् वयम् अभ्यासः किम् अस्ति वैज्ञानिका भाषा अस्ति अस्माकं सम्भाषणशैली अहमपि वदामि यः संस्कृतं सम्यक् जानाति तस्य मेथमेटिक्स् गणित उत्तमं भवति एव नाम गणित तथा संस्कृत एतयोः मध्ये समानता अस्ति यथा तत्र 2+2=4 तादृशपद्धत्या एव एकं एकधातुः आगच्छति एकः प्रत्ययः आगच्छति मिलित्वा तत्र किं भवति पदस्य निर्माणं भवति एकस्य पदस्य वयं निर्माणं कुर्मः चेत् तादृशपद्धत्याः समानपदानां निर्माणं किं भवति सा एव पद्धतिः सा एव प्रक्रिया तत्र किमपि भिन्नता तत्र नास्ति तादृशपद्धतिः व्याकरणस्य अध्ययनं भवति व्याकरणस्य अध्ययनं किं भवति अस्माकं किञ्चित् शास्त्र अध्ययनं भवति वेदान्तिकेषां जनानां रुचिः अस्ति न्यायशास्त्रे कुत्रचित् रुचिः अस्ति शास्त्राध्ययनं केवलं शास्त्र अध्ययनं न शास्त्रानुसारेण अस्माकं व्यवस्था अपि तत्र भवेत् अस्माकं शासनव्यवस्था शास्त्रानुसारेण भवेत् अस्माकं राजकीयव्यवस्था किं भवेत् शास्त्रानुसारेण भवेत् तर्हि किञ्चित् सोपानेन सोपानेन वयं सर्वे गच्छन्तः स्मः अत्र बहु आनन्ददायकः गुरुकुले एतादृशपद्धत्याः संस्कृतेन पठन्ति तत् दृष्ट्वान् केवलम् आगतवान् अधिकं मम ज्ञानं नास्ति किन्तु यदा समयः प्राप्स्यते तत्र निश्चयेन पुनः अहं किं करोमि अत्र आगच्छामि सहायं यदि पाठनकृते किमपि आवश्यकम् अस्ति चेत् तादृशपद्धत्या अपि करोमि पुनः एकवारं स्वामिना चरणेन नमस्कारं कृत्वा अहमत्र विरमामि धन्यवादः जयतु संस्कृतं जयतु भारतमस्तु